पुंडरीकाक्ष पुनातो पुंडरीकाक्ष पुनातो पुंडरीकाक्ष पुनातो। सभी लोग शिखा को स्पर्श करेंगे, पुरुष वर्ग, महिलाएं हाथ जोड़ेंगे। ओम मानस्तोके तनये मान आयुक्यमानो गोकुमानो असेकुरिकामानो वीरानुद्रवामिनो प्रतिहेमन्तः हवामहे हस्तो प्रक्षाल्यम। हाथ धो लीजिएगा। प्राणायाम। चम्मच में जल लेंगे। ओम कारस्य ब्रह्मा ऋषिर्देवी गायत्री छंदः अग्नि परमात्मा देवता शुक्लो वर्ण शरीर शुद्ध्यर्थे सर्वकर्म आरंभे विनियोगः। अपने इष्ट देव का प्रार्थना करेंगे। ओम भू ओम भुवः ओम स्व ओम महा ओम जना ओम तप ओम सत्यम ओम आपो ज्योतिर्षोमृतम ब्रह्मा भूर्भुवः शिवरोम। यजमानः भाले स्वस्ति तिलकम कुर्यात्। अपने मस्तक पर स्वस्ति तिलक लगाएंगे, टीका लगा लीजिएगा। ओम स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। भद्रसूक्त पाठ पठेयुः। हाथ में अक्षत पुष्प लेकर के भगवान का ध्यान करिएगा। ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिर्वशेमहि देवहितं जदायुः। शतमिन्नु शरदो अन्ति देवाजदान चक्राचरसन्दनो नाम पुत्रासो जतमिदनो भवन्ति मानो मध्यारीर्गतायुर्गन्तोः अदितिर्जौरदितिरन्तर्चमदितिर्माता च पिता च पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनत्वम् शान्तिरन्तर्चगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु। भगवान के पास चढ़ा लीजिएगा। हाथ जोड़ करके सभी देवी देवताओं को प्रणाम करिएगा। श्रीमन महागणाधिपतये नमः। लक्ष्मी नारायणाभ्याम नमः। उमा महेश्वराभ्याम नमः। वाणी हिरण्यगर्भाभ्याम नमः। सजी पुरंद्राभ्याम नमः। मातपितृचरण कमलेभ्यो नमः। इष्ट देवताभ्यो नमः। कुल देवताभ्यो नमः। राम देवताभ्यो नमः। वास्तु देवताभ्यो नमः। स्थान देवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। सिद्धि बुद्धि पहिताय श्रीमन महागणाधिपतये नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः ध्रुवकेतुर्गणाध्यक्षो बालचन्द्रो गजानन द्वादशैतानि नामानि या पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवं श्रीवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभिसिद्ध्यार्थसिद्ध्यर्थं पूजितो या सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वाधिसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं ब्रह्माणो ब्रह्मा विष्णु महेश्वरा सरस्वती प्रणम्यादौ सर्वकार्यार्थसिद्धये मंगलमूर्तये गंगणपतये नमो नमः। अतिसंकल्पः हस्ते यच्छत पुष्पाणि च द्रव्यम्। हाथ में जल रखिएगा। जो हम भगवान पार्थिव शिवलिंग का अभिषेक कर रहे हैं उसका संकल्प करेंगे। हाथ में जल, अक्षत, पुष्प, दक्षिणा और थाली के अंदर एक गोल सुपारी रखी हुई होगी। 3 गोल सुपारी रखी है, उसमें से एक गोल सुपारी हाथ में संकल्प के लिए रखिएगा। और जो थाली में तो गोल सुपारी रखी है वो भगवान शंकर जी के पास रख लीजिएगा। गणेश जी महाराज और माता जी के लिए संकल्प करेंगे। ओम विष्णुर्विष्णुर्विष्णो नमः परमात्मने श्री प्राणोत्तमस्य विष्णोराज्ञा प्रवर्तमानस्य अद्य श्री ब्राह्मणोनि द्वितीयप्राधे श्री श्वेतवाराह कल्पे सप्तमे वैवस्वतमन्वन्तरे अष्टाम्यसप्तमे कलियुगे कलिप्रथम चरणे जम्बूद्वीपे भरतखण्डे भारतवर्ष तत्रापि परम पुनीते भारतवर्षे रामराज्ये आर्यावर्तान्तर्गत ब्रह्मवर्तैकदेशे गंगायां पश्चिमे दिग्भागे नर्मदायां प्रयागाद नानातीर्थ युक्ते कर्म भूमौ मध्यरेखायां राजस्थान प्रान्ते अलवर नाम्नि जनपदे विजयनगर पावन प्रांगणे देव ब्राह्मणानां सन्निधौ विक्रम संवत्सरे 2080 साली वानिशा के 1945 पिंगल नामनी संवत्सरे श्री सूर्य दक्षिणायने बर्फा ऋतौ महामंगल प्रथम मासे उत्तमे मासे श्रावण मासे शुभे कृष्ण पक्षे अद्य त्रयोदशीयाम उपरांते चतुर्दशीयाम शुभपुण्यतिथौ मृगशीर्षा नक्षत्रे वृद्धियोगे गरकर्णे परिवारवासरान्वितायां वृषभ राष्ट्रे श्री चंद्रे मिथुन राष्ट्रे श्री चंद्रे मिथुन राष्ट्रे स्थे श्री सूर्ये शेषु गृहेषु यथा यथा राशि स्थान स्थितेषु सत्सु एवं ग्रहगण गुण विशेषण विशिष्टायाम अमुक गोत्रोत्पन्नः अमुक नामाहम। सभी अपना गोत्र का उच्चारण करेंगे, अपने नाम का उच्चारण करेंगे। सपत्नी गोहम सपुत्रस्य सबांधवस्य सकुटुंबस्य बोलिए ममात्मनः मम आत्मनः श्रुति श्रुति स्मृति स्मृति पुराणो पुराणोक्त फल फल प्राप्त्यर्थम प्राप्त्यर्थम अप्राप्त लक्ष्मी अप्राप्त लक्ष्मी प्राप्त्यर्थम प्राप्त्यर्थम प्राप्त लक्ष्मी प्राप्त लक्ष्मी चिरकाल चिरकाल संरक्षणार्थम संरक्षणार्थम कायिक कायिक वाचिक वाचिक मानसिक मानसिक सांसारिक सांसारिक चतुर्विध चतुर्विध पापक्षय पापक्षय द्वारा द्वारा ममाश ममाश विजय विजय आरोग्य आरोग्य प्राप्त्यर्थम प्राप्त्यर्थम धर्म धर्म अर्थ अर्थ काम काम मोक्ष मोक्ष चतुर्विध चतुर्विध पुरुषार्थ पुरुषार्थ सिद्ध्यर्थम सिद्ध्यर्थम आदिदैविक आदिदैविक आधिभौतिक आधिभौतिक आध्यात्मिक आध्यात्मिक त्रिविध त्रिविध ताप ताप शमनार्थम शमनार्थम विपुल विपुल धन धन धान्य धान्य ऋण ऋण रोग रोग दोष दोष क्लेश क्लेश कष्ट कष्ट पीड़ा पीड़ा दारिद्र दारिद्र निवारणार्थम निवारणार्थम व्यापारे व्यापारे लाभार्थम लाभार्थम राज राज सेवायां सेवायां उत्तरोत्तर उत्तरोत्तर वृद्ध्यर्थम वृद्ध्यर्थम सकल सकल मन मन ईप्सित ईप्सित कामना कामना संसिद्ध्यर्थम संसिद्ध्यर्थम आदित्यादि आदित्यादि नवग्रह नवग्रह अनुकूलता अनुकूलता सिद्ध्यर्थम सिद्ध्यर्थम अद्य अद्य शिवरात्रि शिवरात्रि परवांगभूत परमांगसूत्र भगवान भगवान श्री श्री शाम्ब सदाशिव शाम्ब सदाशिव प्रीत्यर्थम प्रीत्यर्थम यथा यथा मिलित मिलित उपचारै उपचारै द्रव्यैः द्रव्यैः पूर्वकं पूर्वकं श्री श्री पार्थिव पार्थिव लिंग लिंग पूजनं पूजनम् अहं अहं करिष्ये। करिष्ये। तदगत्वेन गणपत्यादि पूजनं च दीप पूजनं कुर्यात्। भगवान के चरणों में संकल्प छोड़ दीजिएगा। ओम जाग्रतो दूरमुदैति दैवं तदुपसदैवैति दूरंगमं ज्योतिका ज्योतिरेकं तन्मे मनः शिव संकल्पमस्तु। हस्ते जल अक्षत पुष्पाणि, हाथ में जल अपने अक्षत पुष्प रख लीजिएगा। अपने कुल भैरव का ध्यान करेंगे। ओम तीव्रदंत महाकाय कल्पांत धरणोपमा भैरवाय नमस्तुभ्यं अनुज्ञातुर्महसि। भैरवाय नमः। ध्यानार्थे आवनार्थे सकलोपचारार्थे गंधाक्षत पुष्पाणि समर्पयामि। वरुण भगवान का ध्यान करेंगे। आपके सामने कलश का पात्र रखा हुआ है, ध्यान करेंगे। जिस कलश से अपन सब पूजन कर रहे हैं उस कलश की पूजन करेंगे। हाथ में अक्षत पुष्प लेकर के भगवान वरुण देवता का ध्यान करिएगा। ओम तत्वजामि ब्रह्मणा वन्दमान तदास्ते यजमानो हविर्हेणमानो वरुणे गोत्रसकं समानाय हो प्रमोखेः। अपां पते वं वर्णाय नमः। ध्यानार्थे आसनार्थे सर्वोपचारार्थे गंधाक्षत पुष्पाणि समर्पयामि। हाथ का अक्षत पुष्प भगवान वरुण देवता कलश के अंदर छोड़ दीजिएगा। अनामिका उंगली से स्पर्श करेंगे। ओम गंगे यमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेस्मिन् सन्निधिं कुरु। जल का प्रोक्षण करेंगे अपने ऊपर और अपने सामग्री। ऊर्जे दधातना महेरणाय चक्षसे। देव पूजनम। भगवान दीपक देवता को प्रज्वलित कर लीजिएगा। हाथ में अक्षत पुष्प लेकर के भगवान दीपक देवता का ध्यान करिएगा। आपके पास में दो दीपक होंगे, एक आरती के लिए और एक पूजन के लिए। उन दोनों दीपक में से एक दीपक को प्रज्वलित करने के बाद में हाथ में अक्षत पुष्प लेकर के भगवान दीपक देवता का ध्यान करिएगा। ओम अग्निर्ज्योतिर्ज्योतिरग्निः स्वाहा सूर्यो ज्योति ज्योतिः सूर्यः स्वाहा अग्निवर्चो ज्योतिर्वर्चः स्वाहा सूर्यो वर्चो ज्योतिर्वर्चः स्वाहा ज्योतिः सूर्यः सूर्यो ज्योतिः स्वाहा। देवस्य देवताभ्यो नमः। ध्यानार्थे सकलोपचारार्थे गंधाक्षत पुष्पाणि समर्पयामि। घंट शंखार्चनम पूजनम। घंटी का पूजन करें और उनके और शंख का पूजन करेंगे। हाथ में अक्षत पुष्प लेकर के भगवान शंख देवता और गरुड़ देवता का दोनों का ध्यान करिएगा। ओम पांचजन्याय विद्महे पावनाय धीमहि तन्नो शंख प्रचोदयात्। आगमार्थं तु देवानां गमनार्थं तु रक्षसां घण्टानादं प्रकुर्वीत पश्चात् घण्टां प्रपूजयेत्। भूर्भुवस्सुः घण्ट स्थापयामि। गरुणाय नमः। आवाहयामि सर्वोपचारार्थे गंधाक्षत पुष्पाणि समर्पयामि। गणेश अंबिकयो ध्यानम। आपके पास में थाली में दो गोल सुपारी रखी होगी, उन दोनों का ध्यान करेंगे। एक भगवान गणेश जी महाराज और एक माता जी का ध्यान करेंगे। दोनों का ध्यान करेंगे हाथ में अक्षत पुष्प लेकर के। ओम गणानां त्वा गणपतिं हवामहे प्रियाणां त्वा प्रियपतिं हवामहे निधीनां त्वा निधिपतिं हवामहे पशोमया हवयानि गर्भतमा त्वमजासि गर्भतमा अम्बे अम्बिके बालिके नमाने कश्चन सुभद्रिकां पीलवासिं गणेशम्बिकाभ्यां नमः। ध्यानार्थे सर्वोपचारार्थे गंधाक्षत पुष्पाणि समर्पयामि। फूल को भगवान गणेश जी और माता जी के चरणों में अर्पण कर दीजिएगा। अब भगवान गणेश जी महाराज और माता जी को जल से स्नान कराइएगा। प्रतिष्ठा। ओम मनोज्योतिर्जुगरामाज बृहपतिर्जगमिमं तनोतरिष्टं जगुं समिमं ददातो विश्वे देवा संयमादयन्त्यामो प्रतिष्ठा। प्रतिष्ठा वरदो भव। चार बार जल घुमाएंगे भगवान गणेश जी को और माता गौरी जी को जल से स्नान करवाएंगे। ओम पाद्योपाद्यं समर्पयामि, हस्त्योर्घ्यं समर्पयामि, मुखे आचमनीयं समर्पयामि, सर्वांगी स्नानीयं जलं समर्पयामि। पंचामृत स्नानम। भगवान गणेश जी और गौरी माता को पंचामृत से स्नान कराएंगे। ओम पंचनद्यः सरस्वतीमपि यन्ति स्रोतसः सरस्वती तु पंचदासो देशे भवस्सहिता। पंचामृत स्नानान्ते पुनः शुद्धोदक स्नानं समर्पयामि। शुद्ध जल से स्नान कराएंगे। ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्ताशिनः श्वेतः श्वेताक्षो ऋणसेरुदाय पशुपतये कर्णाजामा अवलिप्ता रौद्रा नभो रूपाः पार्जन्याः। वस्त्रोपवस्त्रम्। आपके पास में नाड़े रखे होंगे, नाड़े का लच्छा भगवान गणेश जी महाराज और माता जी को अर्पण करिएगा। ॐ विवासवासाः परिवीरागासुरेऽनुपद्यायमानः तं धीरास कवलयन्ति स्वाद्यो मनसा देवयन्तः। पूर्वश्वगणे संविकाभ्यां नमः वस्त्रं समर्पयामि, वस्त्रान्ते उपवस्त्रं समर्पयामि। ॐ भुजातो ज्योतिगा परमवरुतमासस्वः पाशो अग्ने विश्वरूपकं पूर्वश्वगणे संविकाभ्यां नमः उपवस्त्रं समर्पयामि। तदोपरान्ते यज्ञोपवीतम्। आपके पास में जनवई रखी होगी, भगवान गणेश जी महाराज को जनवई पिनाना है, माता जी को जनवई नहीं पिनाना है, सिर्फ और गणेश जी को ही जनवई पिनाना है। ओम यज्ञोपवीतं परमं पवित्रं प्रजापतेर्य सहजं पुरस्तात् आयुष्यमग्रं प्रतिमूर्षशुभ्रं यज्ञोपवीतं बलमस्तु तेजः। यज्ञोपवीतान्ते एक आचमनीयं जलं समर्पयामि। एक चम्मच जल छोड़ेंगे। गंधानुलेपनम। भगवान गणेश जी महाराज और माता जी को चंदन लगाइएगा, कुमकुम लगा दीजिएगा। ओम त्वां गंधर्वा गणेश स्वामिन् स्वां बृहस्पतिः त्वामोकरे सोमो राजा प्रधानश्चामुच्यता। ओम भूर्भुवस्सुः गणेश अंबिकाभ्यां नमः चंदानुलेपनं समर्पयामि। अच्छतम्। ॐ अच्छन्नमेव नन्दजप्रिया अधोकत शोकत स्वभानवो विभ्रापतिजो जानभिद्रते हरे। गणेश अंबिकाभ्यां नमः अच्छतान् समर्पयामि। अच्छतान्ते पुष्पमालां समर्पयामि। ओखदे प्रतिमोदतं भगवते पशुपते स्वायुस्वजवरे पारिष्णवः। पूर्वश्वः गणेश अंबिकाभ्यां नमः पुष्पमालां समर्पयामि। दूर्वाङ्कुरान् भगवान गणेश जी को दूर्वा अर्पण करेंगे। ओम कांडात् कांडात् प्ररोहन्ति मरुकः मरुतश्वरी एवानो दूर्वे प्रतनुसहस्रेण सतेन च। पूर्वश्वः गणेश अंबिकाभ्यां नमः दूर्वाङ्कुरान् समर्पयामि। तदोपरान्ते नाना परिमल द्रव्य। ॐ अहिर्भोगैः परिहेति बाहुञ्जाय हेतिं परिबाधमानः सतनो विश्वा भैरान् विद्वान् पुमान् पुमागुंसं परिपातु विश्वतः। पूर्वश्वः गणेश अंबिकाभ्यां नमः नाना परिमल द्रव्याणि समर्पयामि। सुगंधित इत्र। भगवान गणेश जी को और गौरी माता को सुगंधित इत्र समर्पित करेंगे। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात्। गणेश अंबिकाभ्यां नमः सुगंधित द्रव्यं समर्पयामि। धूपं दीपं। भगवान गणेश जी महाराज और माता जी को धूप दीप दिखा दीजिएगा। धूपम दीपम दर्शयामि। धूपान्ते प्रत्यक्ष दीपं दर्शयामि। हस्तौ प्रक्षाल्यम्। धूप दीप दिखाने के बाद में हाथ धो लीजिएगा। नैवेद्य भगवान को फल अर्पण करेंगे, प्रसाद अर्पण करेंगे। ॐ नाभ्या आसीदन्तरिक्षगुं शेषयोः समवर्तता पृथिव्यां भूमिर्दिशः श्रोत्रात् तथा लोकान् आकल्पयन्तः। 4 चम्मच जल छोड़ेंगे। ओम प्राणाय स्वाहा, अपानाय स्वाहा, समानाय स्वाहा, उदानाय स्वाहा, व्यानाय स्वाहा, अमृतापिदा नाम स्वाहा। भूर्भुवस्सुः गणेश अंबिकाभ्यां नमः नैवेद्यं निवेदयामि। समर्पयामि ऋतुफलम्। ॐ जाः फलनिर्जा अफला अपुपाजा सुपिणेः बृहस्पति प्रसूतास्ता नो मुञ्चन्त गुंहसः। भूर्भुवस्सुः गणेश अंबिकाभ्यां नमः ऋतुफलं समर्पयामि। उत्तराभूषणम् उत्तराभरणार्थे जलं समर्पयामि। एक बार जल छोड़ दीजिएगा। चंदन का छींटे देंगे। ॐ अगुं सुनाते अगुं सुहो वृजतां परुभा परो गन्धस्ते सोम मधुमदाय रसो अच्युतः। भूर्भुवस्सुः गणेश अंबिकाभ्यां नमः करोर्धरत्नं चंदनं समर्पयामि। तांबूलं समर्पयामि। आपके पास में लौंग इलायची रखी होगी, लौंग इलायची नैवेद्य के पास में रख दीजिएगा। ओम जत्पुरुगेण हविका देवा जगमतन्वत पसन्दोस्यासीदाजङ्घ्रिमैर्महाशरद्रविः। भूर्भुवस्सुः गणेश अंबिकाभ्यां नमः मुखवासार्थं एला वङ्गं पुङ्गीफलसहितं तांबूलं समर्पयामि। द्रव्य दक्षिणां नैवेद्य में दक्षिणा रख दीजिएगा। ओम हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेकासीत सदाधारः। समर्पयामि। आरार्तिक्यम, भगवान गणेश जी की आरती करेंगे पुष्प से। हाथ में अक्षत पुष्प लेकर के भगवान गणेश जी महाराज की आरती करेंगे अपनी जगह पर बैठकर। ओम इदगुं हवे प्रजननं मे असुरशरीरकं सर्वगणगुं सुस्तये आत्मसनि प्रजाफलि पशुजनि लोकफनि अग्नि प्रजां बहुलां मे करोत्पन्नं पयोरेतुष्मासु दत्ता भूर्भुवस्वः गणेशम्बिकाभ्यां नमः। आरतिक्यं समर्पयामि मंत्रपुष्पाञ्जलि। ॐ जग्नेन जग्नमय जन्त देवास्थानि धर्माणि प्रथमान्यासन्ना देहनाकं महिमानः पूर्वे साध्या सन्ति देवाः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ गणाम्बिकायै च विद्महे कर्मसिद्ध्यै च धीमहि तन्नो गुरुः प्रचोदयात्। भूर्भुवस्वः गणेशम्बिकाभ्यां नमः पुष्पाञ्जलिं समर्पयामि। विशेष अर्घ एक पात्र में सभी सामग्री पुष्प चंदन गंधानुलेपन इत्यादि सामग्री लेकर भगवान गणेश जी का विशेष अर्घ करेंगे। उसके अंदर एक सिक्का रख लीजिएगा और विशेष अर्घ भगवान के ऊपर चढ़ाना है। ओम रक्ष रक्ष गणाध्यक्ष रक्ष त्रैलोक्य रक्षका भक्तानां भयं कर्ता दाता भवार्णवा द्वैमातुर्कृपा सिन्धो स्थानार्तुरको वरदस्तं वरं देहि वाञ्छितं वाञ्छितार्थद। अनेन सफल अर्घेण वरदोस्तु सदा मम। विशेष अर्घ्यं समर्पयामि। भूर्भुवस्वः गणेशम्बिकाभ्यां नमः विशेष अर्घ्य समर्पयामि। प्रार्थना भगवान गणेश जी का और गौरी मैया का प्रार्थना करेंगे। ओम विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगद्धिताय नारायणाय सुप्रियाय विभूषिताय गौरी सुताय गणनाय नमो नमस्ते। त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वसवीर्यं परमासि माया सम्मोहितं देवि समस्तमेता त्वं वै प्रसन्ना भुवि मुक्तिहेतु। कोटि नमस्कारान् समर्पयामि। अग्रे शिव जी की पहले हम प्रतिष्ठा करेंगे। भगवान पार्थिव शिवलिंग जो हमने निर्माण किया है इनकी पहले प्रतिष्ठा करेंगे। ओम अस्य श्री प्राण प्रतिष्ठा मंत्रस्य ब्रह्मा विष्णु महेश्वर ऋषिया ऋग्यजु सामान छन्दांसि क्रियामय वपुः प्राणख्या देवता आम्बेयं हेम शक्ति क्रोम कीलकं देव प्राण प्रतिष्ठापने विनियोगः। ध्यानं शिवस्य ध्यानं। भगवान पार्थिव शिवलिंग का हाथ में अक्षत पुष्प लेकर के ध्यान करिएगा। ॐ ध्याये नित्यं महेशं व्रजदिवं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमग्राभीतिहस्तं प्रसन्नं पद्मासीनं समस्तातिस्तुर्मणिराकृतिं वसानं विश्वाद्यं विश्ववीर्यं निखिलवर पंचवक्त्रं त्रिनेत्रं भूर्भुवस्सुः शाम्ब सदाशिवाय नमः। ध्यानार्थे सर्वोपचारार्थे गंधाक्षत पुष्पाणि समर्पयामि। नंदीश्वर भगवान का पूजन करेंगे। हाथ में अक्षत पुष्प लेकर के भगवान नंदी भगवान का ध्यान करिएगा। ओम आयंगो वृषंक्रमिषदनमातरं पुनः पितरं च प्रयस्तुन्वः। नंदीश्वराय नमः। ध्यानार्थे सर्वोपचारार्थे गंधाक्षत पुष्पाणि समर्पयामि। वीरभद्राय नमः। ध्यानार्थे आगमनार्थे सर्वोपचारार्थे गंधाक्षत पुष्पाणि समर्पयामि। कार्तिकेय नमः। ध्यानार्थे सर्वोपचारार्थे गंधाक्षत पुष्पाणि समर्पयामि। कुबेराय नमः। ध्यानार्थे सर्वोपचारार्थे गंधाक्षत पुष्पाणि समर्पयामि। नागराजाय नमः। ध्यानार्थे सर्वोपचारार्थे गंधाक्षत पुष्पाणि समर्पयामि। शिवस्य ध्यानम्। फिर से हाथ में अक्षत पुष्प लेकर के भगवान पार्थिव शिवलिंग का ध्यान करिएगा। ओम ध्याये महेशं रतिगनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परस्मरावेतिहस्तं प्रसन्नं परमाशीनं समन्तात्मने व्याघ्रकृत्यं वसानं विश्वाद्यं विश्ववन्द्यं निकलवरं पञ्चवक्त्रां त्रिनेत्रं शिवाय नमः। पार्थिवेश्वराय नमो नमः। सकलोपचारार्थे अक्षतपुष्पाणि समर्पयामि। जल से स्नान करवाएंगे भगवान भोलेनाथ को। आपके पास में पानी का कलश रखा हुआ है, भगवान को अच्छे से शुद्ध जल से स्नान कराइएगा। ओम शुद्धवालः सर्वशुद्धवालो मणिवालस्ताश्विनाः श्रेतः श्रेता चोर्णस्ते रुद्राय पशुपतये करणाजामा अमलिता रुद्राणभोरूपाः पार्जन्याः। भूर्भुवः शां सदाशिवाय नमः। शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानं ते पयास्नानं पंचामृतस्नानं। ओम पयः पृथिव्यां पयोखदीतु पयो दिव्यन्तरिक्षे पयो दाः पयस्वतीः प्रतिशः सन्तु मह्यं मा। भूर्भुवस्वः स्वां सदाशिवाय नमः। पयस्नानं समर्पयामि। पयस्नानान्ते तदोपरान्ते पुनः शुद्धोदक स्नानं समर्पयामि। दूध से स्नान कराने के बाद में फिर शुद्ध जल से स्नान कराइएगा और फिर दही से स्नान कराइए भगवान शंकर जी को। ओम दधिक्रावणो अकारिकं कृष्णोरसिवाजिनः सुरभिनो मुखाकर्णयायुगुंगितारिकता। दधि स्नानं समर्पयामि। दधि स्नानान्ते फिर भगवान को शुद्ध जल से स्नान कराइएगा। ओम गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी स्नानार्थं प्रतिगृह्यताम्। शुद्धोदक स्नानं समर्पयामि। शुद्धोदक स्नानान्ते घृत, आप सभी के पास में घी रखा है, घी से भगवान शंकर जी का लेपन करेंगे। भगवान को घी से स्नान कराइएगा। ओम घृतं निरुचे घृतमस्य जोनिर्घृते श्रितो घृतमस्य धाम अनुपदमा वयमारे स्वाहा घृतं ऋतवश्यव्यं मा। सदाशिवाय नमो नमः। घृतस्नानं समर्पयामि। मधुस्नानं। ओम मधुपादारिदायते चरन्ति सिन्धवः माध्वीर्णः सन्तोकधीः। ओम मधुपातारितायते मधुचरन्ति सिन्धवः माध्वीर्णः बन्धोकधीः। मधुनक्तमुतोकसो मधुमत्पार्थिवो गिरयः मधुजोरुष्णः पिता। मधुस्नानं समर्पयामि। पुनः स्नानान्ते शुद्धोदक स्नानं मा। भगवान का शुद्ध जल से स्नान कराइएगा। शुद्ध जल से स्नान कराने के बाद में शक्कर से स्नान कराइएगा। शर्करा स्नानं मा। ओम अपागुं रसमुद्वयसगुं सूर्ये सन्तगुं समाहितं मा। अपागुं रसयोरवतं को गृहाणत्वं पयाम गृहीतो वीन्द्राय त्वाजुष्टं गृहाणवीरिक्ते जोनिरिन्द्राय त्वाजुष्टतमं मा। शर्करा स्नानं समर्पयामि। शर्करा स्नानान्ते शुद्धोदक स्नानं मा। भगवान का शुद्ध जल से स्नान करा दीजिएगा। शुद्ध जल से स्नान कराने के बाद में पंचामृत, आपके पास में दूध, दही, घी, शहद, शक्कर, इन सभी चीजों को मिलाकर पंचामृत बना करके भगवान को स्नान कराइएगा पंचामृत का। ओम पंचनद्यः सरस्वती मपियन्ति स्रोतसः सरस्वती तु पंचासो देशे भवत्सरिता। श्याम सदाशिवाय नमो नमः। पार्थिवेश्वराय नमो नमः। पंचामृत स्नानं समर्पयामि। भगवान को फिर शुद्ध जल से स्नान कराइएगा। ओम शुद्धवालः सर्वशुद्धवालो मणिवालस्ताश्विनाः श्वेतः श्वेतचोरुणस्ते रुद्राय पशुपतये कर्णाजामा अवलिप्ता रौद्रानभोरूपाः पार्जन्याः। शुद्धोदक स्नानं समर्पयामि। शुद्धोदक स्नानान्ते गंधोदक स्नानं। भगवान को एक दोने के अंदर, एक कटोरी के अंदर चंदन घोल करके भगवान का स्नान कराइएगा। ओम त्वां गंधर्वाकर्णस्त्वामिन्द्रस्त्वा बृहस्पतिः त्वामोकले सोमो राजा विद्वान् स्नानमुच्यत। चंदगंधानुलेपनं समर्पयामि। स्नानं समर्पयामि। स्नानान्ते सुगंधित द्रव्य, भगवान को सुगंधित द्रव्य से स्नान कराइएगा। ओम त्र्यंबकं जयामहे सुगंधिं पुष्टिवर्धनं मा उर्वारुकमिव मृत्योर्मुक्षीयमामृतात्। शाम्ब सदाशिवाय नमः। शुद्ध इत्रोदक स्नानं समर्पयामि। पुनः शुद्धोदक स्नानं समर्पयामि। वस्त्रोपवस्त्रम्। आपके पास में कलावा रखा हुआ है, नाड़े का कलावा भगवान को शंकर जी को अर्पण कर दीजिएगा। ओम निवासवासाः परवेद्याः सहस्रयन तं धीरासा गमनन्ति पाद्यो मनफा देवयन्तः। श्याम सदाशिवाय नाम वस्त्रोपवस्त्रं समर्पयामि। वस्त्रान्ते यज्ञोपवीतं समर्पयामि। भगवान शंकर जी को यज्ञोपवीत पिनाइएगा। ओम यज्ञोपवीतं परमं पवित्रं प्रजापतेय सहजं पुरस्तादायुष्यवक्रं प्रतिमुरुषोग्रं यज्ञोपवीतं बलमस्तु तेजः। यज्ञोपवीतं समर्पयामि। गन्धानुलेपनम्। भगवान को चंदन लगा दीजिएगा। ओम त्वां गन्धर्वा अगणस्त्वामिन्द्र त्वां बृहस्पतिः त्वामोकदे सोमो राजा विद्वान् शिवान्तमुच्यत। गन्धोदक स्नानं गन्धोदक स्नानान्ते अच्छतं समर्पयामि। ओम क्षन्नमीमदन्तप्रिया अधोखदस्तोकदशवानवो हरि। अच्छतान्ते पुष्पमालां समर्पयामि। ओखदेः प्रतिमोदमं पुष्पवते पशोवरे अस्वाय सजवरे वीरुदः पारिषणवः। पुष्पमालां समर्पयामि। बिलपत्रम्। ओम नमो बिल्विने च कवचिने च नमो वर्मिणे च वरोधिने च नमः श्रुताय च सुसेनाय च नमो दुन्दुभ्याय च अनन्याय च। बिलपत्रं समर्पयामि। नाना द्रव्यम एक पुष्प में सभी सामग्री लगाकर एक फूल के अंदर सभी सामग्री अबीर गुलाल हल्दी मेहंदी कुमकुम सभी भगवान के चरणों में अर्पण कर दीजिएगा एक फूल लगा करके। ओम हेरेभ्यो वै हे परे दिवा हुञ्जाया हेतिं परिवादमानः स्तमो विश्वाभिर्णानि मृदान् पुमान् पुमान् कुशं परिपातु विश्वतः। नाना पल्पद्रव्याणि समर्पयामि। धूपं दीपं च दर्शयामि। धूपान्ते प्रत्यक्ष दीपं दर्शयामि। हस्तो प्रक्षाल्यं नैवेद्यम। भगवान को धूप दीप दिखाने के बाद में हाथ धो लीजिएगा। हाथ धोने के बाद में भगवान को नैवेद्य लगा दीजिएगा। ओम नाभ्या नैवेद्यांते 4 चम्मच जल। ओम प्राणाय स्वाहा, अपानाय स्वाहा, समानाय स्वाहा, उदानाय स्वाहा, व्यानाय स्वाहा। मध्ये मध्ये पानीयम् उत्तरापोषणं जलं समर्पयामि। ऋतुफलं समर्पयामि। फल को स्पर्श करिएगा। ओम जाह फल निर्जा अबला पाजा सुपणेः बृहस्पति वसुस्तास्तानो मुञ्चन्त कुम्भसः। चंदनं चर्चयामि। चंदन से छींटा करेंगे। ओम अकुं सुनाते अकुं शहो प्रजतां परुखा परो गन्धते सोमतुमताय रसो अच्युतः। तांबूलम। भगवान के नैवेद्य के पास में तांबूल रख दीजिएगा। लौंग इलायची तांबूलम समर्पयामि। ओम चतुर्गेण हविका देवा जगमतन्वत वसन्तोऽस्यासीदाज्यं ग्रेगमयमहासरध्वभिः। उर्वश्वागणेशम्बिकाभ्यां नामुखवासार्थं एलालवङ्ग पुङ्गीफलसहितं तांबूलं समर्पयामि। द्रव्य दक्षिणा। नैवेद्य में दक्षिणा रख दीजिएगा। ओम हिरण्यगर्भः समग्रदारे भूतसजातः पतिरेकासीद सदाधार पृथिवीजामुदेमां पशुभिः देवाय अभिकारिदेवा। द्रव्य दक्षिणां समर्पयामि। आरार्तिक्यं समर्पयामि। पुष्पांजलिं समर्पयामि। दक्षिणायां समर्पयामि। प्रार्थये। ॐ ध्याये नित्यं महेशं रजनिभं चारुचन्द्रावतंशं रत्नाकल्पोज्ज्वलाङ्गं प्रशमिगर्भाभीतिहस्तं प्रसन्नं पद्मासीनं समन्तातिशूलैर्व्याकृत्यं वशानां विश्वाद्यं शिवं पंचवक्त्रं त्रिनेत्रं। न्यास करेंगे। ॐ मनो ज्योतिर्जगदामाजसबृहपतिर्जगमिमन्तनोदरिष्टं जगगुं संयन्दधातो विश्वे देवा सैमादयन्तामो प्रतिष्ठा। जजमान सभी अपने हृदय पर हाथ लगाएंगे और जजमान पत्नी जो बैठे हैं पास में वो हाथ जोड़ के बैठेंगे। ओम अवोधग्निः समिधा जनानां प्रतिधेनुं विवायते मुखा सम्माजेवाय प्रभया ज्ञानः प्रभानवः। स्त्रेनाकामच्छ भूशीर्षे स्वाहा। शीर्षों स्पर्श करिएगा। ॐ मूर्धानन्दिवो अर्धिं पृथिव्या वैश्वानरमता जातमग्निं कविगुं सम्राजमतिथिं जनानां मासन् पात्रे जनयन्तु देवाः शिखाय मकट। शिखा को स्पर्श करिएगा। ॐ ब्रह्माणि देवर्मणा छादयां सोमस्ता राजा मृतेन उस्तामा उरोर् यो वरुणस्ते गृणोतु जनयन्तं वदन्तु कवचाय। ओम दोनों भुजाओं को स्पर्श करिएगा। ॐ विश्वतश्चोरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतिष्वात शम्बाहुयत्नपति संवत्ते द्यावा भूमि जनयन् देव एकः। दोनों नेत्रों को स्पर्श करिएगा। ॐ मानस्तोके तनये मानवायुकिमानो गोकुमानो स्वे गुरे मानो वीरानुद्रवामिनो वदेरभिमन्तः सतिविद्वाहवामहे। सिर के ऊपर से एक बार हाथ घुमा करके 3 बार ताली बजा दीजिएगा। अस्त्राय फट शिवस्य ध्यानम्। हाथ में अक्षत पुष्प लेकर के भगवान पार्थिव शिवलिंग का ध्यान करिएगा। मृत्युंजय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीड़ितं कर्म बंधनये। भगवान पार्थिवेश्वर भगवान का अभिषेक करेंगे। मन में श्री शिवाय नमस्तुभ्यम का जाप करते हुए भगवान का अभिषेक करेंगे। आपके पास में दूध रखा हो तो ठीक, नहीं तो अन्यथा जल रखा होगा, जल से भगवान का अभिषेक करेंगे। चलिए भगवान का अभिषेक करेंगे। मन में श्री शिवाय नमस्तुभ्यम का जाप करते हुए भगवान पार्थिव शिवलिंग का अभिषेक करेंगे। ओम नमस्ते रुद्रमन्य बहुदोदैनवे नमः बाहुभ्यं मुदते नमः जाते रुद्रशिवातनो घोरा पापनाशने नयान सर्वासन्नमया गिरिसन्नविचाकशेः जामि गुंगिरिसन्तस्त्रिभिवस्तैर्शिवाङ्गिरितां गुरुमाहि गुंसेः पुरुगञ्जगतशिवे नमः पदापचे जतानः सर्वं जगदशुं सोमना असताद्यबोधदिवक्ता प्रथमो दैव्यो भिक्के अहिंस सर्वाण्यं वयं सर्वाजिदान्यो धराचे परासवासौ अरुणो सुमङ्गलः जेतैन रुद्रावितो दिक्ष्मृताः पवित्रफो वैखाकुलेणैमहे असौजो वसति नीलगिरिवो विलोहितः उदैनं गोपादर्शनं सदाचासजोर्यातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय वीडुके अतौजो शिवाभ्यो करन्नमः प्रपञ्चतन्वनस्तद्यो राक्त्यो जनाम्मा जास्यते सत्यवः पराता भगवो भपा विजन्नो कपर्दिनो विशल्यो मानवा हुताने सन्तसायकामसुनिकन्दति जाते हेतेर्मुरुष्टमास्ते बभूवते धनुः तयास्मान् कृतया परिभुजा परिते धन्वनो हेतेर्स्मान् वृत्तुसतः तौ विपतस्वारे अस्मिन् देहितं मा विदधनुष्टुगुं शस्त्रजपते कुद निफिर्जफल्यानां मुखाशिवो नः सुमनाभ नमस्कायुधायानार्तादिकमेवाभ्यामुत्ते नमो भाव्यां धन्वने मानव मानवमानो रकं मानुचन्दमतमानुचितं मानो वैः वितर्कोर्मानः प्रियासङ्गोर्द्रनेकास्तोकीर्तने मानायुष्मानो भोगमानो श्रीकुरीर्कः मानो वीरान्तवागिनो वधैर्यन्ता सद्वाहर नमः संभवाय च मयो भवाय च नमः शङ्कराय च नमस्कराय च नमः शिवाय शिवतराय च। ॐ स्वस्ति न इन्द्रो वृषभः स्वस्ति नः भूका विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः सोमः बृहस्पतिर् ददातु मयः पृथिव्यां पयः मयीकमयो दिव्यन्तरिक्षे पयोधाः बृहस्पतिः प्रतिशासन्तु मयं मा विष्णोर्राटमसि विष्णोः विष्णोः सूर्यष्णो ध्रुवो शिक्षे द्वैत्वा अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशवो देवता ऋता देवता द्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पति देवतेन्द्रो देवता वरुणो देवता। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाथ भवे भविष्यं भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रदाय सर्वभूतगमनाय नमो नमोनाय नमः घोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते स्तुरुद्रुभ्येभ्यः त्रिपुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मापतिर्ब्रह्मणो ब्रह्मा शिवो मे अस्तु सदा शिवो मा ओम शिवो नाम सुन्दे पिता नमस्ते अस्तु मा हिमं निवर्ततां न्यायमेकाध्याय त्रिजाय। सुवृता सुवीर्याय विश्वानि देव सवितुर्दुरितानि पराशुभ चतुरन्तन्य आशुभ। द्यौहौ शान्तिरन्तर्जगं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि। ॐ सर्वेषां वा एकवेदामृतमभिमुच्यते। ॐ शान्तिः शान्तिः शान्तिः। अस्तमृताभिषेको अस्तु अस्तमृताभिषेकः। श्री शाम्ब सदाशिवार्पणम् अस्तु। बोले शिव पार्वती पतये हर हर महादेव हर। भगवान का अभिषेक पूर्ण हुआ। अब भगवान को शुद्ध जल से स्नान कराइएगा। भगवान को अच्छे से शुद्ध जल से स्नान कराइएगा। ओम शुद्धवानः सर्वशुद्धवारो मणिवानदाश्विनः श्वेतः श्वेताक्षोरमस्ते रुद्राय पशुपतये कर्णाजामा अमृता रौद्रा नभोरूपाः पार्जन्याः। शुद्धोदकस्नानं समर्पयामि। वस्त्रोपवस्त्रं भगवान को वस्त्र पहनाइएगा। कलावा नाड़े का लच्छा भगवान को पिनाइएगा। ओम वासवासाः स्वाध्यो मनसा देवयन्तः। वस्त्रं समर्पयामि। वस्त्रान्ते यज्ञोपवीतम्। ॐ यज्ञोपवीतं परमं पवित्रं प्रजापतेर्सहजं पुरस्तादायुष्मग्रं प्रतिमोषोग्रं यज्ञोपवीतं फलमस्तु तेजः। यज्ञोपवीतान्ते एकाचमनीयं जलं समर्पयामि। एकाचमनी जल छोड़ दीजिएगा। गंधानुलेपनम भगवान को चंदन लगा दीजिएगा। ओम सोमो राजा गंधान्ते अच्छतं समर्पयामि। अच्छतान्ते पुष्पमालां समर्पयामि। पुष्पमालिकायां समर्पयामि। पुष्पं समर्पयामि। ओपरेः प्रतिमोदं पुष्पतेः प्रचोपरेः स्वस्वरे वीरुतः पार्ष्णवः। पुष्पमालां समर्पयामि। बिलपत्रं भगवान को बिलपत्र अर्पण करिएगा। ओम नमो बिल्विने च कवचिने च नमो पर्विणे च वरोधिने च नमः श्रुताय च सुसेनाय च नमो दुन्दव्याय च अनन्याय च। अब जो आपके पास में सामग्री रखी हुई है, गेहूं रखे हुए हैं, गेहूं भगवान को अर्पण करेंगे। 21 दाने जो गेहूं के रखे हैं। ओम धान्यमफिधेनु हि देवाना प्राणात्तो दानायत्वा व्यानायत्वा दीर्घावन प्रभीतिमायुकेदां देवो वः सविता हिरण्यपाणे प्रतिक्रमणा छिद्रेण पाणिना चक्षुवेत्वां महीनां पयोषे। कमलगट्टे कमलगट्टे जो आपके पास में रखे हुए हैं 5। श्रीश्च तेलशीर्ष पद्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमशिरौ व्याप्तं शरण्यकाण मुम्बैकाण सर्वलोकं वैकाण। अच्छत चावल के दाने 108, आखे चावल के दाने जो 108 रखे हैं वो समर्पित करें। अच्छन्नमेव प्रियादोगतस्तोगत शुभानो भ्रानुष्टयामते जो जानमिन्द्रते हरे। काली मिर्च, काली मिर्च जो आपके पास में रखी हुई है वो काली मिर्च भगवान शिव को समर्पित करें। ओम अर्धनिष्क्रांते वासो युद्धमानो महाशुरा तया महाशिना देव्या फिरचित्वा निपातितः। काली तिल, काली तिल जो आपके पास में रखी हुई है। ओम रियाश्च मे जावाश्च मे मकाश्च मे तिलाश्च मे मुद्गाश्च मे कलवाश्च मे प्रियंगवश्च मे मेवडाश्च मे श्यामकाश्च मे नीवाराश्च मे गोधूमाश्च मे मासूराश्च मे जग्नेन कल्पन्ताम। धतूरा, धतूरा शिव जी को समर्पित करें। गोपदेः प्रतियोदं पशुपतेः प्रभोवरेः स्वास्मचित्वरे विरुतः पार्श्वः। बिल्वपत्र, बेलपत्र शिव जी को अर्पित करेंगे साथ। ओम नमो बिल्वने च कवचने च नमो परमिणे च वरुणिने च नमः सुताय च सुमेनाय च नमो बन्धव्याय च अनन्याय च। शमी पत्र, शमी के पत्ते। सन्नो देवी हविषया आपो भवन्तु पीतये संजोरस्रवन्तु नः। गुलाब के फूल। गोपदेः प्रतिमोदं पशुपतेः प्रशोवरेः अस्वास्वचितवरे वीरः पार्ष्णवः। शाम्ब सदाशिवाय नमः। नैवेद्यम् ॐ नाभ्या आशीरन्तरिक्षगुं शेषोयोः समर्पणाभ्यां श्रोत्रातना लोकान् अकल्पयन्ना। नैवेद्यान्ते आचमनीयं जलं समर्पयामि। ॐ प्राणाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। मध्ये मध्ये पाणिमुद्रापोषं जलं समर्पयामि। मुखशुद्ध्यार्थे शकलताम्बूलं समर्पयामि। पुङ्गीफलं महादिव्यं नागवित्रं एलादिचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्णामि। द्रव्यदक्षिणा ॐ चित्पुरुषेण हविका देव यवतन्पतो वसन्तो स्यासीदाज्यं ग्रीष्मै नमः शरदभिः। स्वाद्गुण्यार्थे द्रव्यदक्षिणां समर्पयामि। प्रार्थये। हाथ जोड़ के भगवान से प्रार्थना करना है कि हे भगवान, आज की पूजा में हमसे किसी भी प्रकार की गलती हो गई हो तो हमें अपना बालक समझ करके क्षमा कर दीजिएगा। ॐ गंगा तरंग रमणीय जटाकलापं गौरी निरंतर विभूषित वाम भागा नारायण प्रियमलंग मदापहारं वाराणसी पुरपते भज विश्वनाथ। श्री श्याम सदाशिवाय नमः। प्रार्थना पूर्वकं कोटि नमस्कारान् समर्पयामि। आराध्य भगवान की आरती के लिए सभी लोग तैयार हो जाएं। अपने अपने टीवी का आवाज थोड़ा तेज कर लें और मोबाइल की आवाज तेज कर लें। अपने घर में जो गरुड़ घंटी हो वो बजाएं। बड़े प्रेम से बाबा की आरती उतारें। ऐसा महसूस होना चाहिए कि आज शिवरात्रि के दिन भोले बाबा सा परिवार हमारे घर में लक्ष्मी समृद्धि वैभव रिद्धि सिद्धि कुबेर भंडारी को लेकर पधारे हैं। बड़े भाव से आरती करिए सभी लोग अपने। श्री शिवाय नमस्तुभ्यम। हर हर महादेव। पूज्य गुरु जी पंडित प्रदीप मिश्रा जी के द्वारा सावन शिवरात्रि का पूजा विधि। पूज्य गुरु जी पंडित प्रदीप मिश्रा जी के द्वारा 23 जुलाई को दिन किया जाएगा। तो इसी विधि से सावन शिवरात्रि का भव्य पूजा आप अवश्य करें अपने घर पे। पूज्य गुरु जी पंडित प्रदीप मिश्रा जी 23 जुलाई के दिन शिवरात्रि का पूजा कराएंगे। तो ऐसा ही अपने घर में पूजा अवश्य करें। तो आशा करती हूँ यह वीडियो पसंद आई होगी। वीडियो पसंद आई होगी तो वीडियो को लाइक करें और हमारे यूट्यूब चैनल पर नए हैं तो चैनल को सब्सक्राइब कर लें और कमेंट में ओम नमः शिवाय लिखना ना भूलें।